Yeah.
नमसा विधेमते यच्छं चर्योश्च मनुरायजे पिता तदस्याम तव रुद्र प्रणीतौ उदमानमुक्षितम् पितरं मोत मातरम् प्रियामानः तनुवो रुद्ररीरिषः मानो गोषु मानो अश्वेषुरीरिषः हविष्मन्तो नमसा विधेमते क्षयद्वीराय सुम्नमस्मे ते अस्तु अधि च देव ब्रूहि
अथाचनः शर्म यच्छ सुविश्रुतं गत्ता सदं युवानम् भीमम् उवहत्नमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन् निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तो परिद्वेषस्य दुर्मतिरधायो अवस्थिरा मघवद्भ्यः तनुष्व मघवद्भ्यस्तनुष्व शिवो न सुमना भव परमे वृक्ष आयुधं निधाय कृतिं वसाना आचर पिनाकम् बिभ्रदागहे किरिद विलोहित नमस्ते अस्तु भगवः
सहस्रगुम् एतयोन्यमस्मन् निवपन्तु ताः सहस्राणि सहस्रधा बाहुवो सव हेतयः मुखाकृति समस्त लोका